अभिवादये अहमस्मि गवीशद्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। समुद्रक्षेत्रे भारतस्य शक्तिः वर्धमाना। मुम्बै महानगरे प्रधानमन्त्री नरेन्द्र मोदी INS सूरत, INS नीलगिरि, INS वाघशीर इत्येतान् आधुनिकजलपोतान् राष्ट्राय समर्पयेत्। सहैव नवी मुम्बै स्थले अपि इस्कॉन मन्दिरस्य अपि कुर्यात् प्रधानमन्त्री लोकार्पणम्। दिल्ली विधानसभा निर्वाचनक्रमे प्रवर्धितं दृश्यसामग्र्याश्रितं युद्धम्। राहुल गान्धी पुनरपि दर्शितवान् केजरीवालं दर्पणम्। अद्य परवेश वर्मा, कैलाश गहलोत, अवध ओझा, रमेश बिधूड़ी इत्येतान् समेत्य अन्ये अपि विशिष्टाः प्रत्याशिनः प्रपूरयेयुः नामाङ्कनानि। मथुरायाः शाही ईदगाह इत्येतेन सम्बद्धे विवादप्रकरणे उच्चतमन्यायालये अद्य भवेत् वादश्रवणम्। मस्जिद प्रबन्धनेन तावत् स्वयाचिकायाः निरसनात् परम् उच्चन्यायालयीयः निर्णयः न सर्वथा स्वीकृतः अस्ति। प्रयागराज महाकुंभे सम्पन्नम् अभवत् आस्था संपुष्टं प्रथमम् अमृतस्नानम्। श्रद्धालुजनेषु योगी प्रशासनेन विहिता पुष्पवृष्टिः अपि। खो-खो क्रीडायाः विश्वचषक प्रतियोगितायां भारतीय महिलावृन्देन दक्षिणकोरियादलं विरुध्य जयेन आरब्धं स्वीयाभियानम्। अपरत्र पुरुषवृन्देन स्वकीय द्वितीयसङ्घट्टे ब्राजील दलं पराजितम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य महाराष्ट्र प्रवासं कुर्यात्। तत्र च प्रवासावधौ असौ मुम्बै स्थिते नौसेनायाः जलपोत निर्मातृस्थले INS सूरत, INS नीलगिरि, INS वाघशीर इति त्रीन् अग्रणी युद्धपोतान् राष्ट्राय समर्पयेत्। त्रयाणां प्रमुख नौसैन्ययुद्धपोतानां जलावतरणं रक्षानिर्माणक्षेत्रे समुद्रसुरक्षायां च वैश्विकरूपेण अग्रणी भूमिका प्रतिपादनपरं भारतीयं दृष्टिकोणं साकारं कर्तुं महत्त्वपूर्णा काचित् उपलब्धिः स्यात्। P-15B गाइडेड मिसाइल डिजास्टर इति परियोजनायाः चतुर्थः अन्तिमः च युद्धपोतः INS सूरत इत्याख्यः विश्वस्मिन् विद्यमानेषु उत्कृष्टेषु विध्वंसकयुद्धपोतेषु अन्यतमः अस्ति। एतस्मिन् प्रतिशतं 75% स्वदेशीसामग्रीणाम् उपयोगः जातः। एषः युद्धपोतः अत्याधुनिकैः शस्त्रैः उन्नतसम्पर्कक्षमताभिः च समन्वितः अस्ति। P-17A स्टील्थ फ्रिगेट परियोजनायाः प्रथमः युद्धपोतः INS नीलगिरिः अस्ति। एतस्य संरचनं भारतीय नौसेनायाः युद्धपोत डिज़ाइन ब्यूरो इत्येतद्द्वारा कृतमस्ति। तत्रैव P-75 स्कॉर्पियन परियोजनायाः षष्ठः अन्तिमः च जलान्तरवर्तिपोतः INS वाघशीरः। जलान्तरवर्तिपोतनिर्माणक्षेत्रे भारतस्य वर्धमानायाः विशेषज्ञतायाः प्रतिनिधित्वं करोति अयं जलपोतः। अथ एतस्य निर्माणं फ्रांस देशस्य नौसेना समूहस्य सहयोगेन कृतमस्ति। भारतीय ऋतुविज्ञान विभागस्य सार्धैकशततमस्य स्थापना दिवसस्य विशिष्टम् अवसरम् उपलक्ष्य आयोजिते समारोहे प्रधानमन्त्री नरेन्द्र मोदी ह्यः राष्ट्रं ऋतुविज्ञानदृष्ट्या सर्वथा सज्जं जलवायुस्तरादिकं च समुन्नतं विधातुं मिशन मौसम इत्यस्य किं वा ऋतुविज्ञानाभियानस्य प्रवर्तनं कृतवान्। एतस्य अभियानस्य उद्देश्यं ऋतुविज्ञानक्षेत्रस्य समग्रनिरीक्षणार्थम् अत्याधुनिकप्रविधीनां समुन्नतप्रणालीनां च सविकासम् उच्चस्तरीयक्षमताप्रापणम् अस्ति इति। प्रधानमन्त्री समुचित जलवायुस्तरयोः अथ जलवायुपरिवर्तनस्य च मिथः समग्रानुकूलनोद्देश्येन अन्वितं IMD विजन 2047 इत्येतं विवरणविशेषमपि प्रकाशितवान्। यत्र ऋतुविज्ञानगता पूर्वसूचना, तत्सम्बद्धा समुचिता व्यवस्था, जलवायुपरिवर्तननिवारणयोजनाः च सम्मिलिताः सन्ति। प्रधानमन्त्री नरेन्द्र मोदी तावदत्र उक्तवान्, प्राकृतिकापदानां दुष्प्रभावं न्यूनीकर्तुम् अस्माभिः ऋतुविज्ञानविभागस्य अधिकतमकार्यक्षमताप्राप्तिः सर्वथा आवश्यकी अस्ति इति।
तेन उक्तं यत् अद्यत्वे वयं तासाम् आपदानां दिशापरिवर्तनविषये सफलतां संवर्जयन्तः स्मः, यासां पूर्वत्र नियतिरूपं परिभाव्य ततः तटस्थाः भवितुं विवशाः भवामः स्म। तत्रैव प्रधानमन्त्री एतस्मिन् अवसरे भारतीयां ऋषिपरम्परां स्मरन् एतस्याः वैज्ञानिकताम् अथ ऋषिभिः कृतम् अनुसन्धानमपि प्रशस्तवान्। हमारे ऋषियों ने ग्रहों की स्थितियों को समझा। हमने राशियों, नक्षत्रों और मौसम से जुड़ी गणनाएं की। कृषि पराशर ऋषि और बृहद संहिता जैसे ग्रंथों में बादलों के निर्माण और उनके प्रकार तक उस पर गहरा अध्ययन मिलता है। कृषि पराशर में कहा गया है, अतिवातम च निर्वातम, अति उष्णम चाति शीतलम, अत्यभ्रंच निर्भ्रंच षड्विधम मेघ लक्षणम। अर्थात हायर और लोअर एटमॉस्फेरिक प्रेशर, हायर और लोअर टेम्परेचर, इनसे बादलों के लक्षण और वर्षा प्रभावित होती है। आप कल्पना कर सकते हैं, सैकड़ों हजारों वर्ष पूर्व बिना आधुनिक मशीनरी के उन ऋषियों ने, उन विद्वानों ने कितना शोध किया होगा। कांग्रेस दलेन दिल्ली विधानसभा निर्वाचनम् आलक्ष्य प्रत्याशिनां तृतीया सूचिः सम्प्रकाशिता अस्ति। एतस्यां हि तृतीयसूच्यां 16 संख्याकानां प्रत्याशिनां नामानि योजितानि सन्ति। तेषु प्रत्याशिषु मुण्डका इत्यासनात् धर्मपाल लकड़ा इत्यसौ, हरिनगरासनात् प्रेम शर्मा, आरकेपुरम इत्यतः विशेष टोकस इत्यसौ, ओखला निर्वाचनक्षेत्रात् अरीबा खान इत्यसौ अथ गोकलपुरासनात् ईश्वर बागड़ी इत्यसौ च निर्वाचनसङ्गरे भवेयुः। कांग्रेस दलीयः नेता अथ नवदिल्ल्यासनतः कांग्रेस दलस्य प्रत्याशित्वं भजमानः सन्दीप दीक्षितः आप दलस्य संयोजकम् अरविन्द केजरीवालं वाचा लक्षितवान्। असौ उक्तवान् यत् अरविन्द केजरीवालस्य निस्वार्थपरम् एकमपि कार्यं प्रदर्शयतु इति। तेन आक्षिप्तं यत् केजरीवालविरुद्धं ये अपि प्रश्नाः उत्थापिताः तेषु एकस्य अपि प्रश्नस्य उत्तरं दातुं तस्मिन् साहसस्य सर्वथा अभावः अस्ति इति। आम आदमी पार्टी इत्येतत् दलं विरुध्य भाजपा कार्यकर्तृभिः दिल्ल्याः नॉर्थ एवेन्यू स्थिते आरक्षिस्थात्रे प्राथमिकी पञ्जीकारिता। दिल्ल्यां विधानसभा निर्वाचनक्रमे आम आदमी पार्टी इत्यनेन दलेन भाजपा नेतुः अथ च गृहमन्त्रिणः अमितशाहस्य विषये जनसञ्चारमाध्यमेषु आपत्तियुतं किञ्चित् प्रकाशनं कृतम्। एतदेव प्रकाशनं विरुध्य भाजपेति दलेन आम आदमी पार्टी इत्येतत् विरुध्य आरक्षिस्थात्रे विरोधसमन्विता प्राथमिकी पञ्जीकारिता। आम आदमी पार्टी इत्यनेन दलेन प्रधानमन्त्रिणः मोदिनः अथ गृहमन्त्रिणः अमितशाहस्य चित्राणि कृत्रिमबुद्धिप्रविधिना परिवर्त्य भाजपा नेत्रोः चलच्चित्रेषु परिवर्तनं कृतम् इति आरोपः आपदले अस्ति। अवधेयं यत् आम आदमी पार्टी इति दलेन जनसञ्चारमाध्यमेषु विविधानां सन्देशानां प्रकाशनं कृतमस्ति। रक्षामन्त्री राजनाथ सिंहः ह्यः जम्मू इत्यत्र कथितवान् यत् पाकाधिकृत काश्मीरं विना जम्मू काश्मीरम् अपूर्णम् अस्ति, अथ एतत् क्षेत्रं पाकिस्तानदेशाय विदेशी क्षेत्रमात्रमस्ति। रक्षामन्त्री तत्र पाकाधिकृतं काश्मीरं भारतस्य मुकुटमणित्वेन प्रतिपादितवान्। अखनूर इत्यस्य टाण्डा आर्टिलरी ब्रिगेड इत्यस्य नवक्रमिके सशस्त्रबलवयोवृद्धदिवसकार्यक्रमे सम्बोधयन् राजनाथ सिंहः उक्तवान् यत्
पाकाधिकृतकाश्मीरस्य प्रयोगः आतङ्कवादसञ्चालनार्थं क्रियमाणमस्ति। तत्र आतङ्कवादिभ्यः प्रशिक्षणशिबिराणि अपि सञ्चाल्यन्ते। अथ च सीमावर्तिक्षेत्रेषु लॉन्चपैड इति प्रक्षेपणस्थलानि अपि निर्मीयन्ते। भारतप्रशासनं सर्वं जानाति। वस्तुतः पाकिस्तानेन एव शीघ्रातिशीघ्रम् एतत् अवरोद्धव्यम्। असौ एतदपि उक्तवान् यत् पाकाधिकृतकाश्मीरे निवसन्तः सम्मानप्रदजीवनात् वञ्चिताः स्थाप्यन्ते इति। मथुरायाः शाही ईदगाह इत्येतेन सम्बद्धे विवादप्रकरणे उच्चतमन्यायालये अद्य वादश्रवणं भवेत्। मस्जिद् प्रबन्धनेन तावत् स्वयाचिकायाः निरसनात् परम् उच्चन्यायालयीयः निर्णयः न सर्वथा स्वीकृतः अस्ति। ध्यातव्यमस्ति यत् उच्चन्यायालयेन निर्णीतमासीत् यत् ईदगाह इत्येतस्य स्थलस्य धार्मिकचरित्रं निर्धारणीयम् इति। अथ महाकुम्भसम्बद्धा वार्ता। प्रयागराजे समायोज्यमानस्य भव्यस्य दिव्यस्य च महाकुम्भस्य शोभा नितरां दर्शनीया आलक्ष्यते। ऐषमः महाकुम्भस्य प्रथमम् अमृतस्नानं ह्यः मकरसङ्क्रान्तेः शुभे अवसरे अनुष्ठितं गतम्। एतस्मै पवित्रस्नानाय देशस्य प्रत्येकक्षेत्रेभ्यः आगताः नागासाधवः सर्वेषां ध्यानम् आकृष्टवन्तः। नागासाधूनां निश्चिन्तं पदयात्रासम्पादनम् अथ भक्तिभावप्रकटीकरणं सर्वेभ्यः मनोमोहकम् असिद्ध्यत्। महाकुम्भे नागासाधूनां दर्शनार्थं लक्षशः जनाः समूहे स्थिताः दृष्टाः। देशस्य दक्षिणवर्तिषु राज्येषु देशवासिनः पोङ्गल्पर्वणः भव्यतया आयोजनं कृतवन्तः। तमिलनाडुराज्यस्य थुथुकुडी इत्यत्र जनाः उत्साहेन पोङ्गल्पर्वणः आचरणं कृतवन्तः। एतत् पर्व जनवरी मासस्य मध्यावधौ तमिलमासस्य थाई इत्यस्य आरम्भं सूचयति अथ च सस्यागमनमपि बोधयति। खो-खो क्रीडायाः विश्वचषकप्रतियोगितायां भारतीयमहिलावृन्देन दक्षिणकोरियादलं विरुध्य स्वीयाभियानं जयेन आरब्धमस्ति। अपरत्र पुरुषवृन्देन स्वकीयद्वितीयसङ्घट्टे ब्राजील्दलं तत्र पराजितम्। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।